विश्वेशं सच्चिदानन्दं वन्देऽहं योऽखिलं जगत् चरीकर्ति बरीभर्ति सञ्जरीहर्ति लीलया। अहं तनुजा ज्योतिकर श्री सोमनाथ संस्कृत विश्वविद्यालये व्याकरणविभागे सहायक आचार्यरूपेण कार्यरता अस्मि। अद्य शास्त्रपरिचयप्रकल्पे व्याकरणशास्त्रे द्वितीयः पाठः। ह्यः अस्माभिः व्याकरणशास्त्रस्य प्रारम्भबिन्दुः कः, व्याकरण इति शब्दस्य व्युत्पत्तिः का, व्याकरणशास्त्रस्य प्रारम्भः कः, प्रारम्भबिन्दुः कः, तदनन्तरं व्याकरणशास्त्रस्य सर्वपरिचितः सर्वेषु प्रसिद्धः ग्रन्थः अष्टाध्यायी इत्येतस्मिन् विषये पठितम्। अद्य तावत् सन्धिविषये किञ्चित् पठामः। अयं शास्त्रपरिचयप्रकल्पः तावत् सर्वेषां सामान्यजनानां कृते अपि च छात्राणां कृते अपि वर्तते। तस्मात् अत्र विषयकाः प्रमुखाः बिन्दवः अत्र पाठ्यन्ते अद्य, न तु अतीव यत् काठिन्यरूपं किमपि वर्तते तद् अत्र वयम् अद्य न पठामः। सन्धिः इति शब्दः तु अस्माभिः श्रूयते सर्वदा। सन्धिः इति शब्दः सम् उपसर्गपूर्वक धाधातोः कि प्रत्ययेन साधितः भवति। सन्धिः इति शब्दः सम् उपसर्गपूर्वक धाधातोः किः इति प्रत्यये कृते साधितः। सन्धिर्नाम किं तर्हि? व्युत्पत्तिरूपेण यथा प्रत्ययः भवति ततश्च सन्धि इति शब्दः तस्य व्युत्पत्तिः दीयते। परम् अद्य व्याकरणशास्त्रे सन्धिः इत्यस्य शब्दस्य अर्थः कः? सन्धिर्नाम किं? सन्धिर्नाम आदेशः। आदेशः नाम किं? कस्यचित् स्थाने कस्यचित् अन्यः भवति। यथा गुरुः अद्य पाठयति छात्रान्, श्वः सः अन्यं ग्रामं गच्छति, तस्मात् पाठनं न शक्यं, परं तस्य पुत्रः पाठयति श्वः अग्रिमे दिने। गुरोः पुत्रः पाठयति, तस्मात् गुरोः स्थाने पुत्रः आगच्छति। तद्वत् कस्यचित् वर्णस्य स्थाने कोऽपि आदेशः भवति। अत्र सन्धिविषयकम् इदं नाम सन्धिः नाम आदेशः। आदेशः नाम कस्यचित् वर्णस्य कोऽपि आदेशः भवति। सः कस्य भवति, कदा अयं भवति, केन निमित्तेन अयम् आदेशः भवति इति उक्तौ वर्णस्य स्थाने अयम् आदेशः भवति। कदा अयम् आदेशः भवति? एकस्मात् वर्णः अन्यः वर्णः उपतिष्ठति तदा। यथा रमा इति शब्दः, ईश इति शब्दः, आकारादुपरि इकारः, उभयोः स्थाने एकारः भवति, तदा रमेश इति शब्दः भवति। तस्मात् एकाररूपः अयम् आदेशः अकारस्य इकारस्य च स्थाने भवति। अथवा इत्यपि, इति अपि, इकाराद् अनन्तरः अकारः आगतः, तस्मात् इकारस्य स्थाने यकारः भवति। तत्र यकारोऽयम् आदेशः इकारस्य स्थाने। केन निमित्तेन अयम् आदेशः भवति? अन्येन समीपस्थेन वर्णेन निमित्तेन अयम् आदेशः भवति। यदि इति वदति इति वर्तते, तर्हि इकाराद् अनन्तरः वकारः वर्तते, तस्मात् इकारस्य यकारः न भवति। इकारात् अपरः यदि अकारः भवति, तदा एव इकारस्य स्थाने यकारः भवति इत्यत्र। तस्मात् अन्यः यः समीपस्थः वर्णः वर्तते, स तावत् निमित्तम् अन्यस्य वर्णस्य परिवर्तनाय। आदेशः नाम किं? कश्चन परिवर्तनं।
इकारस्य स्थाने यकारः आगच्छति, अकारस्य स्थाने आकारः आगच्छति, इकार अकार इकारयोः स्थाने एकारः आगच्छति, किञ्चित् परिवर्तनं भवति वर्णविषयकं, स नाम सन्धिः। अथवा ओम सहनाववतु इत्यादि मंत्रे नौ इत्यत्र अन्त्यः उकारः, आवतु इत्यत्र आदिमः आकारः यदा समीपम् आगच्छतः तदा एचोयवायावः इति सूत्रेण नौ इत्यस्य औकारस्य स्थाने आव् इत्य आदेशः भवति, सहनाववतु इति भवति। अत्र औकारस्य स्थाने आव् इति आदेशः, औकारस्य स्थाने आव इति औकारस्य परिवर्तनं जातम् आव रूपेण। किमर्थं जातं? यतोहि अकारः तत्र आगतः समीपे। तस्मात् सन्धिर्नाम कश्चन आदेशः, सः कदा भवति? यदा अन्यः वर्णः समीपे भवति, सः वर्णः निमित्तरूपः वर्तते किञ्चित् परिवर्तनाय तस्य वर्णस्य। तस्मात् वयं वदामः वर्णानां सामीप्ये सन्धिः भवति। तदेव पाणिनिना उक्तं संहितायाम् इति सूत्रेण। संहितायाम् इत्यधिकारः षष्ठेऽध्याये प्रथमपादे द्विसप्ततितमं सूत्रं, षष्ठेऽध्याये तृतीयपादे अपि संहितायाम् इत्यधिकारः, ततश्च अष्टमेऽध्याये प्रथमपादस्य अन्ते अपि तयोर्यवावचि संहितायाम् इत्यस्मात् संहितायाम् इति पदं सर्वत्र अनुवर्तते। तस्मात् अष्टाध्याय्यां तत्र संहितायाम् इति अधिकारः त्रिवारं वर्तते, अधिकारत्रयम्। अधुना प्रथमः यः संहितायाम् इति अधिकारः स तावत् षष्ठेऽध्याये प्रथमपादे। संहिता नाम किं? वर्णानाम् अतिशयितः सन्निधिः संहिता। वर्णानाम् अतिशयितः सन्निधिः संहिता, तदेव पाणिनिना उक्तं परसन्निकर्ष संहिता इत्येतस्मिन् सूत्रे। ततश्च संहिता वर्णानाम् अतिशयिता सन्निधिः अपि अस्ति, परं सः सन्निधिः कीदृशः रूपः? यदि नाम एकस्य वर्णस्य उच्चारणे यावान् प्राकृतिकः कालः अपेक्षते तावान् एव कालः यदा दीयते, तदनन्तरम् अन्यः वर्णः उच्चार्यते, तदनन्तरम् अन्यः वर्णः उच्चार्यते, एकैकः वर्णः तस्य तस्य प्राकृतिकसमयेन उच्चार्यते। यथा अकारः इति ह्रस्वः तस्मात् एकमात्रिकः, आकारः इति दीर्घः तस्मात् द्विमात्रिकः, तत्र व्यञ्जनं भवति तर्हि अर्धमात्रिकं भवति। व्यञ्जनात् अपरं यः स्वरः भवति सः यदि ह्रस्वः अस्ति तर्हि एकमात्रिकः, दीर्घः अस्ति तर्हि द्विमात्रिकः इति प्राकृतिकः समयः उच्चारणे यदा वर्तते तावान् एव तादृशः एव सन्निधिः तत्र अपेक्षते संहितायां, तदा संहिता भवति। संहिता तदा न भवति यदा अद्य अहम् एकं वर्णम् उच्चारयामि, श्वः एकं वर्णम् उच्चारयामि, तादृशी स्थितिः तदा संहिता नास्ति। तादृशां स्थित्यां संहिता अस्ति इति वयं न वक्तुं शक्नुमः। संहिता कदा अस्ति? यदा वर्णानाम् उच्चारणे यः प्राकृतिकः समयः दीयते ततः अधिकः समयः न दीयते, तदा संहिता भवति। तस्यां संहितायाम् एकस्य वर्णस्य निमित्तेन अन्यस्य वर्णस्य यदा परिवर्तनं जायते, अन्यस्य वर्णस्य यदा आदेशः जायते, तदा सन्धिः भवति। सन्धीनां कति प्रकाराः सन्ति? सामान्यतया सन्धीनां त्रयः प्रकाराः सन्ति। अच्सन्धयः, हल्सन्धयः, विसर्गसन्धयश्च। सिद्धान्तकौमुद्यां तावत् प्रकृतिभावः ततश्च स्वादिसन्धि इति आहत्य पञ्चप्रकाराः सन्धीनाम् उक्ताः। तथापि सामान्यजनानां कृते अथवा सामान्यज्ञानस्य कृते अच्सन्धीनाम् एते सन्धीनाम् अच्सन्धयः, हल्सन्धयः, विसर्गसन्धयः इति प्रायः त्रयः प्रकाराः उच्यन्ते। अष्टाध्यायीम् अनुसृत्य सन्धीनाम् अन्यौ द्वौ प्रकारौ अपि वक्तुं शक्यते। कौ तौ?
एकादेशरूपः सन्धिः, एकादेशेतररूपः सन्धिः। एकादेशेतरः सन्धिः इति प्रचलितः शब्दः नास्ति, परम् एकादेशः इति प्रचलितः शब्दः। तस्मात् यः एकादेशरूपः सन्धिः न अस्ति सः देशेतरः सन्धिः इति अहं वदामि। एकादेशरूपः सन्धिः नाम किम्? यदि ए प्लस बी इति वर्तते, ए वर्तते ततश्च बी वर्तते, उभयोः स्थाने सी इति आदेशः भवति, तादृशः एकादेशरूपः सन्धिः। एकादेशेतरः सन्धिः कथम्? ए प्लस बी वर्तते, ए इत्यस्य स्थाने सी भवति, बी तर्हि तत्र परिवर्तितः नास्ति। तस्मात् उभयोः वर्णयोः स्थाने यदा एकः आदेशः तदा एकादेशरूपः सन्धिः। एकस्य वर्णस्य स्थाने प्रायः पूर्वस्य वर्णस्य स्थाने यदा एक आदेशः भवति सः एकादेशेतरः सन्धिः। एकादेशसन्धिः पाणिनिना एकः पूर्वपरयोः इत्यनेन साधितः। एकः पूर्वपरयोः इति किञ्चन अधिकारसूत्रं षष्ठे अध्याये प्रथमपादे। तेन किम् उक्तम्? उभयोः वर्णयोः स्थाने एकः आदेशः भवति। एकः पूर्वपरयोः इति सूत्रम् एकादेशसन्धेः अधिकारसूत्रम्। अच् सन्धिषु एव एकादेशरूपाणि सूत्राणि वर्तन्ते। अधुना के अच् सन्धयः? अच् इत्युक्ते स्वराः। स्वरेषु परस्परं जायमानानि वर्णपरिवर्तनानि अच् सन्धयः। उदाहरणं तावत् रमा ईशः। अत्र आकार ईकारयोः स्थाने एकारः भवति, तेन रमेशः इति रूपं सिद्ध्यति। अत्र आकारः नाम ए, ईकारः नाम बी, तस्य स्थाने एकारः नाम सी, ए प्लस बी, उभयोः स्थाने सी, तस्मात् अयम् एकाररूपः आदेशः एकादेशः उभयोः वर्णयोः स्थाने भवति। अच् सन्धि नियमानाम् उदाहरणानि कानि? अच् सन्धि नियमानां कानिचित् उदाहरणानि: सवर्ण दीर्घ संधिः, गुण संधिः, वृद्धि संधिः, यण् संधिः। अत्र एते प्रमुखाः सन्धयः। पररूप एकादेश, पूर्वरूप एकादेश इति सन्धिद्वयमपि अत्र नियोक्तुं शक्यते, परं प्रायः सामान्यज्ञानाय एते सन्धयः समीचीनाः भवितुम् अर्हन्ति। कः सवर्णदीर्घः सन्धिः? सवर्णदीर्घसन्धेः प्रमुखान् नियमान् इत्थं वक्तुं शक्नुमः। यदा अकारः अथवा आकारः वर्तते, तदनन्तरम् अकारः अथवा आकारः भवति, तदा उभयोः स्थाने आकारः भवति। उदाहरणं तत्र अपि, तत्रापि, तथा अस्तु, तथास्तु। अत्र तत्र अपि इत्यत्र अकारादुपरि अकारः आगच्छति, तत्र उभयोः स्थाने सवर्णदीर्घः भवति आकारः। तथा अस्तु इत्यत्र आकारः पूर्वः भवति, अकारः परः भवति, उभयोः स्थाने आकारः भवति। तथैव इकारात् अथवा ईकारात् अनन्तरम् इकारः अथवा ईकारः आगच्छति, तदा उभयोः स्थाने सवर्णदीर्घरूपः ईकारः आदेशः भवति। उदाहरणं तावत् इति इच्छति, इति इच्छति, सति ईशः, सतीशः। तदनन्तरम् उकारादनन्तरम् अथवा ऊकारादनन्तरं यदा उकारः अथवा ऊकारः आगच्छति, तदा उभयोः स्थाने ऊकारः भवति। उदाहरणं साधु उक्तं, साधु उक्तं, वधू उक्तिः, वधूक्तिः। उभयोः उकारयोः स्थाने दीर्घः एकः ऊकारः। कश्च गुणसन्धिः? गुणसन्धेः प्रमुखनियमान् इत्थं वक्तुं शक्नुमः। अकारात् अथवा आकारात् यदा इकारः अथवा ईकारः आगच्छति, तदा उभयोः स्थाने एकारः। राम इति, रामेति, रमा ईशः, रमेशः। अत्र अकारादुपरि रामेति इत्यत्र अकारादनन्तरम् इकारः आगतः, रमेशः इत्यत्र रमा
आकाराद् अनन्तरम् ईकारः आगतः ईशः इत्यस्य। तस्मात् रमेश उभयोः स्थाने एकारः। अन्यः प्रकारः गुणसन्धेः अकारः अथवा आकारः तदनन्तरं यदा उकारः अथवा ऊकारः तदा उभयोः स्थाने ओकारः। उदाहरणं तावत् रङ्ग उत्सवः। रङ्ग इत्यत्र अकारः, उत्सव इत्यत्र उकारः, रङ्गोत्सवः इति ओकाररूपः उभयोः स्थाने आदेशः। वाम ऊरु वामोरु उभयोः स्थाने ओकारः। कः वृद्धिसन्धिः? वृद्धिसन्धेः प्रमुखान् नियमान् इत्थं वक्तुं शक्नुमः। अकारः अथवा आकारः इत्यस्य अनन्तरम् एकारः अथवा ऐकारः तदा उभयोः स्थाने ऐकारः रूपः आदेशः। यथा तथा एव, तथैव। तथा इत्यत्र वर्तमानः आकारः तदनन्तरम् एव इत्यस्य एकारः उभयोः स्थाने ऐकारः, तस्मात् तथैव इति रूपं भवति। तथैव इति सन्धिः वृद्धिसन्धिः। तव ऐश्वर्यम्, अत्र तव इत्यत्र अकारः, ऐश्वर्य इत्यस्य ऐकारः, उभयोः स्थाने ऐकारः। अकारात् अथवा आकारात् अनन्तरम् ओकारः अथवा औकारः भवति, तदा वृद्धिसन्धिः भवति, उभयोः स्थाने औ। गङ्गा ओघः गङ्गौघः। गङ्गा शब्दस्य अन्तिमस्य आकारः, तस्य तदनन्तरम् ओघ इत्यस्य शब्दस्य ओकारः, उभयोः स्थाने औकारः। तव औत्सुक्यम्, तव इत्यत्र वर्तमानः अकारः, औत्सुक्यम् इत्यत्र वर्तमानः औकारः, उभयोः स्थाने औकारः। एषः वृद्धिसन्धिः। कः च यण्सन्धिः? यण्सन्धेः प्रमुखान् नियमान् इत्थं वक्तुं शक्नुमः। इकारः वर्तते अथवा ईकारः वर्तते, तदनन्तरं कोऽपि स्वरः, परं सः स्वरः इकारवर्जः, इकारः मास्तु। इकारं विहाय अन्यः कोऽपि स्वरः यदा इकारात् अथवा ईकारात् अनन्तरम् आगच्छति तदा इकारस्य स्थाने यकारः भवति। अधुना सवर्णदीर्घसन्धिः, गुणसन्धिः, वृद्धिसन्धिः इत्यत्र सर्वत्र अस्माभिः दृष्टं यत् उभयोः वर्णयोः स्थाने एकः आदेशः आसीत्, तदेव एकादेशरूपसन्धिः आसीत्। परम् अत्र तावत् इकारस्य स्थाने यकारः भवति, अनन्तरः यः वर्णः भवति तत्परः यः वर्णः स्वरः भवति तत्तु तावत् तथैव तिष्ठति। उदाहरणम् इत्यपि, इति अपि। इकारात् अनन्तरः अकारः, अकारः निमित्तम् इकारस्य यत्वे, इकारस्य य आदेशे, तस्मात् यकारेण इकारः तत्र यकाररूपः इकारस्य आदेशः भवति, ततश्च अकारः तस्य परिवर्तनं न भवति, तस्मात् इत्यपि इति तत्र यण्सन्धिः। गच्छति एषः, गच्छत्येषः। गच्छति इत्यत्र अन्तिमः यः इकारः भवति तस्य यकारः भवति, निमित्तं किम्? अग्रिमः एकारः। एकारः तदवस्थः, तस्य परिवर्तनं न भवति, तस्मात् अयम् एकादेशरूपः सन्धिः नास्ति। पूर्वस्य वर्णस्य परिवर्तनं भवति। पूर्वस्य नाम पूर्वस्य पदस्य अन्तिमस्य वर्णस्य स्थाने कश्चन अन्यः वर्णः आगच्छति। अपरः परः यः वर्णः स्वरः भवति स तु तथैव अवतिष्ठते। उकारः ऊकारः तदनन्तरं कोऽपि स्वरः यदा आगच्छति तदा उकारस्य अथवा ऊकारस्य स्थाने वकारः भवति। अत्रापि उकारस्य परिवर्तनं भवति वकाररूपेण, परं परः यः स्वरः वर्तते
यः उकारवर्जः स्वरः भवति वर्तते तदा सः स्वरः तदवस्थः एव। उकारवर्जः स्वरः अथवा इकारवर्जः स्वरः इति किमर्थं वयं वदामः? यतोहि इकारात् अपरः इकारः अथवा उकारात् अपरः उकारः भवति तर्हि सवर्णदीर्घः सन्धिः भवेत्। तस्मात् अत्र यदा इकारवर्जः इकारात् अन्यः उकारात् अन्यः स्वरः आगच्छति उकारात् अनन्तरं तदा उकारस्य वकारः भवति। यथा खलु अयम् इत्यत्र उकारस्य स्थाने वकारः खल्वयम्। अत्र अकारः तावत् अयम् इति यद् अग्रिमं पदं वर्तते तत्र यः अकारः प्रारम्भिकः तत्र अकारस्य तु तदवस्थः केवलं पूर्वस्य पदस्य अन्तिमः यः उकारः तस्य वकारादेशः। साधु इदं साध्विदम्। अत्रापि साधु इत्यत्र वर्तमानस्य उकारस्य वकारः इदम् इत्यत्र वर्तमानस्य इकारः यः निमित्तं वर्तते उकारस्य वकारादेशे स तु नैव परिवर्तते। के नाम हल् सन्धयः? हल् इत्युक्ते व्यञ्जनानि। व्यञ्जनानां स्थाने जायमानानि वर्णपरिवर्तनानि हल् सन्धयः। उदाहरणं तावत् तद् लीनः इत्यत्र दकारस्य स्थाने लकारः भवति। इत्थं तल्लीनः इति रूपं सिद्ध्यति। हल् सन्धि नियमानाम् उदाहरणानि कानि? हल् सन्धि नियमानाम् उदाहरणानि कानिचिदेव उदाहरणानि अत्र प्रस्तूयन्ते। श्चुत्वसन्धिः, जश्त्वसन्धिः, चर्त्वसन्धिः। कः श्चुत्वसन्धिः? यदा सकारः ककारः थकारः दकारः धकारः नकारः इति पूर्वस्य पदस्य अन्ते वर्तते तदग्रिमं पदं यदि शकार चकार छकार जकार झकार ञकार इत्यनेन प्रारभते नाम अग्रिमस्य पदस्य प्रारम्भिकः वर्णः श च छ ज झ य इति इत्येतेषु एकः वर्तते तदा क्रमेण तेषां स्थाने सकारः त थ द ध न इत्येतेषां स्थाने श छ ज झ य एते वर्णाः भवन्ति। कथं? तच्चलति, तत् चलति। तकारस्य स्थाने चकारः, तत् चलति। उज्ज्वलं, दकारस्य स्थाने जकारः, उज्ज्वलम्। तस्मात् अयं श्चुत्वसन्धिः। को नाम जश्त्वसन्धिः? यथा कोऽपि झल् वर्तते तदनन्तरं स्वरः वर्तते अथवा हश् वर्तते तदा झलां स्थाने जश् भवति। झल् हश् जश् एते प्रत्याहाराः सन्ति। झल् नाम सर्वे व्यञ्जनाः केवलम् अनुनासिकानां तत्र समावेशः नास्ति। हश् इति वर्णः तावत् तत्र अनुनासिकाः मृदुवर्णानां हकार यकार रेफ लकार नाम अन्तस्थानां तत्र समावेशः अस्ति। उदाहरणं जश्त्वसन्धेः वा ईशः वागीशः। अत्र किं भवति? ककारः झल् झल् प्रत्याहारे आगच्छति नाम ककारः व्यञ्जनं वर्तते परम् अनुनासिकं न वर्तते तस्मात् वा झल् ककारः झल् प्रत्याहारे आगच्छति। तदनन्तरं कश्चन स्वरः आगच्छति यथा ईशः तत्र ककारस्य स्थाने गकारः भवति तत् भिन्नं। ककारात् अनन्तरं घकारः आगच्छति तस्मात् ककारस्य स्थाने दकारः भवति तद् भिन्नम्। को नाम चर्त्वसन्धिः? झल् तथा च खर्। यदा झल् इति वर्णस्य अनन्तरं खर् प्रत्याहारे वर्तमानः वर्णः आगच्छति तदा झलां स्थाने चर् भवति। झल् खर् चर् एते प्रत्याहाराः। झल् वयम् अधुना जानीमः झल् नाम किम्।
खर् नाम क ख छ ठ ठ च ट त च क प च श स एते खर् प्रत्याहारे वर्तन्ते। उदाहरणं सुहृद् करोति, दकारस्य तकारः चर्त्वं सुहृत् करोति। षड् सहस्राणि, दकारस्य स्थाने टकारः षट् सहस्राणि। ये नाम विसर्गसन्धयः विशिष्टेषु वर्णेषु परेषु पूर्वत्र वर्तमानस्य विसर्गस्य स्थाने जायमानानि परिवर्तनानि विसर्गसन्धयः इति उच्यन्ते। उदाहरणं तावत् कः तत्र। कः तत्र इत्यत्र विसर्गस्य स्थाने सकारः भवति, इत्थं कस्तत्र इति रूपं सिद्ध्यति। विसर्गसन्धयः नाम विसर्गस्य स्थाने केचन आदेशः भवन्ति। अधुना अत्र कस्तत्र इत्यत्र विसर्गस्य स्थाने सकारः भवति, कदाचित् विसर्गस्य स्थाने ओकारः भवति, कदाचित् विसर्गस्य लोपः भवति इति नैकानि उदाहरणानि विसर्गसन्धिषु वर्तन्ते। अत्र तावत् दिङ्मात्ररूपेण प्रस्तुतं यत् विसर्गस्य स्थाने सकारः भवति, एषः विसर्गसन्धिः। अत्र किं पठितम् अस्माभिः अद्य? अस्माभिः पठितं यत् सन्धिः नाम कश्चन आदेशः, सः वर्णस्य स्थाने वर्णेन निमित्तेन भवति, वर्णः एव तस्य निमित्तं भवति। सः सन्धिरूपः आदेशः संहितायाम् एव भवति। ततश्च सः सन्धिरूपः आदेशः संहितायाम् एव भवति। ततश्च सन्धीनां प्रकाराः सन्ति। तत्र अस्माभिः अच् सन्धिः नाम स्वरसन्धिः, हल् सन्धिः नाम व्यञ्जनसन्धिः, ततश्च विसर्गसन्धिः इति सन्धित्रयस्य उदाहरणानि दृष्टानि। तेषां च नियमाः अपि दृष्टाः। अद्य एतावता अलम्। धन्यवादाः।